नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्र प्रधानमंत्री श्री नरेन्द्रमोदी महोदयः जपान् राष्ट्र प्रधानमन्त्रिणा श्रीमत्या सहै तगैच्या महोदयया साकं कृतेन भाषणानुसारेण जपान् राष्ट्रात् 10 लक्षं कोटि रूप्यकाणां निक्षेपाः भारतराष्ट्रं प्रति आगच्छन्ति। भारतराष्ट्रे प्रवर्तमानानां जपान् राष्ट्र वाणिज्यगण संघाः द्विगुणीकर्तुमपि भाषणे दृश्यकाय समुद्रसुरक्षा ऊर्जं वाणिज्यमेखलासु च परस्परसहकरणं दृढीकर्तुं च हस्ताक्षरं कृतवन्तौ स्तः। श्रीनरेन्द्रमोदीं स्वभ्राता इति रूपेण विशेषीकृत जपान् राष्ट्र प्रधानमन्त्री पसिफिक् मेखलासु शांति समृद्ध्यर्थं भारतराष्ट्रेण सह वर्तिष्यति इति प्रास्तौत्। भारतराष्ट्र राजधान्यां दिल्ली राज्ये यमुना बसार नाम नगरप्रदेशे अनधिकृत स्वायत्तीकरणं निरोद्धुं कृतनिर्णये 300 परिवाराः विनष्टभवनाः एव अजायन्त। जून् मासस्य 25 दिने एव डेल्ही विकास प्राधिकरणं दिल्ली महानगरपालिका सभा च संयुक्तरूपेण कृतायां प्रतिक्रियायाम् एव ईदृशदौर्भाग्यसम्भवः अभवत्। यमुना नद्याः प्रलयमेखला देशे एते भवनाः स्थास्यन्ति इत्येव महानगरपालिका अधिकृताः विशदीकरणं कुर्वन्ति। परम्परया देशेऽस्मिन् वसत्सु एतेषु जनेषु पुरोहिताः, कल्पकाः, पुष्पविक्रेतारः, नौकाम् अवलम्ब्य जीवितं नयन्तः जनाश्च अन्तर्भवन्ति। स्वेषां पुनरधिवासानि दुस्सहानि भवन्तीति ते परिवेदनानि कुर्वन्ति च। धन्यवादः।